ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोग। अर्जुन उवाच जयसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरेमान् नियोजसि केशव व्यामि श्रेणयो वाक्येन बुद्धिं मोहयसि मे तदेकं वद निश्चित्य येन श्रेयो अहमाप्नुयाम्। श्री भगवान उवाच लोके अस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। जनान् योगेन सांख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भात् नैष्कर्म्यं पुरुषः स्नुते न च सन्स्नादेव सिद्धिं सन्धिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते हि अवश्य कर्म सर्व प्रकृतिर्जैर्गुणे। कर्मेन्द्रियाणि संयमे ये आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते। यस्त्विन्द्रियाणि मनसा नियम्य आरभते अर्जुन कर्मेन्द्रिय कर्म योगम शक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो हि कर्मण शरीर यात्रापि च तेन प्रसीद्येत् कर्मण यजनार्थात् कर्मणो अन्यतर लोको अयं कर्म बंधन तदर्थं कर्म कौन्ते मुक्त संग समाचर स यजन प्रजा सृष्ट्वा पूर्ववाच प्रजापति अनेन प्रसृष्य धौमेस्वस्तु इष्टकाम दुख देवान् भावयता नयन्ते देवा भावयन्तु व परस्परं भावयन्त श्रेय परम वापस्यत् इष्टान् भोगान् वो देवा दास्यन्ते यज्न भाविता त्यर्थतान् प्रदायेभ्यो यो भुङ्क्ते स्तेनैव स यज्न शिष्टासीन सन्तो मुच्यन्ते सर्वकिल विषये भुजन्ते इति त्वगम् पापा ये पचन्त्यात्म कारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् अन्न संभव यजनात् भवति पर्जन्यो यज्न कर्म समुद्भव कर्म ब्रह्मोद्भवम् विधि ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ने प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति इह अगायुरेन्द्रिय रामो मोगं पार्श्व जीवति यस्त्वातं रतिरेव स्यादातं तृप्तस्य मानवात्मन्यव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृते नार्थो न कृते न कश्चन चास्य सर्वभूतेषु कश्चित् अर्थव्यापाश्रय तस्मात् सक्तः सततं कार्यं कर्म समाचरः अशक्तो हि आचरण कर्म परमाप्नोति पुरुषः कर्मणे हि संसिद्धिमास्थिता जनकादय लोकसंग्रहमेवापि सम्पश्यन् कर्तुम् अर्हसि। यद्यदाचरति श्रेष्ठ तद्देवेतरो जनस्य यत् प्रमाणं कुरुते लोकस्ततत् अनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किंचन नानुवक्तव्यं वाप्तव्यं वर्तेय च कर्मणि यदि हयन्न वर्तेयं जातु कर्मणे तन्द्रितः मम वर्तमानो वर्तन्ते मनुष्य पार्थ सर्वस्य उत्सिदेयुरुमे लोका न कुर्यां चेदहं संघर्षे च कर्ता श्यामुपन्यामिमा प्रजा शक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वान् तथा शक्तः चिकीर्षुर्लोकसंग्रहम् न बुद्धिभेदं जनयेदज्ञानां कर्म संज्ञानां जोषेत् सर्वकर्माणि विद्वान् युक्त समाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वस्य अहंकार विमूढ़ात्मकर्ता मिति मन्यते तत्त्ववितु महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुण सम्मूढ़ा सजन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नवित् न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्य अध्यात्मं चेतसा निराशैर्निर्ममो भूत्वा युध्यस्य ज्विगज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते ते अपि कर्मभिः ये त्वेतदभ्य सूयन्तो नानुतिष्ठन्ति मे मतं सर्वजनान् विमूढान् स्थान् विधि नष्टान् चेतस सदृशं चेष्टते स्वस्य प्रकृतिजनान्वानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्य इन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयोर्वशमागच्छेतो यस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणप्रधर्मात् समनुष्ठितात् स्वधर्मनिधनं श्रेयप्रधर्मो भयावह। अर्जुन उवाच अत्केन प्रयुक्तो अयं पापं चरति पुरुषः अनिच्छन् अपि वार्ष्णे बलादि नियोजितः। श्री भगवान उवाच कामेश क्रोधेश रजोगुण समुद्भवे माशनो महापाप्मा विधियन् मिहि वैरिणं धूमेन व्रियते वह्निर्यथा दर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा धनेत् मावृतम् आवृतं जनान्मेतेन जनानिनो विनित्य वैरिणा कामरूपेण कौन्ते दुष्पुरेण नलेन च इन्द्रियाणि मनोबुद्धिरस्य अधिष्ठानमुच्यते एतैर्विमो यत्ते जनान्मावृत्य देहिनम् तस्मात् त्वम् इन्द्रियाण्याद्यो नियम्य भर्तर्सर्पात्मानं प्रजहि ह्येनं जनान् विजनानाशनम् इन्द्रियाणि पराण्याहुरीन्द्रियेभ्यः परं मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु स एवं बुद्धे परम बुद्ध्वा संस्तभ्य आत्मानम् आत्मना जयि शत्रु महाबाहो कामरूपं दुरासदम्। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्रीकृष्णार्जुन संवादे कर्म योगो नाम तृतीयोऽध्यायः।